अक्षि अक्षि मम अक्षि अक्ष्याम् अस्ति लोचकम्। अक्षि अक्षि मम अक्षि अक्ष्यामस्ति लोचकम्। वामदक्षिणलोचकम् उपरि अधः लोचकम्। वामदक्षिणलोचकम् उपरि अधः लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। वाम उपरि लोचकं दक्षिण अधः लोचकम्। वाम उपरि लोचकं दक्षिण अधः लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। दक्षिण उपरि लोचकं वाम अधः लोचकम्। दक्षिण उपरि लोचकं वाम अधः लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। उपरि दक्षिण अधः वामः वृत्ताकारं लोचकम्। उपरि दक्षिण अधः वामः वृत्ताकारं लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। उपरि वामः अधः दक्षिणवृत्ताकारं लोचकम्। उपरि वामः अधः दक्षिणवृत्ताकारं लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। लोचकं लोचकम् अक्ष्यामस्ति लोचकम्। हस्ते करतलघर्षणं सम्यक् जनयतु औष्ण्यं। हस्ते करतलघर्षणं सम्यक् जनयतु औष्ण्यं। करतले चषकस्याकारं निमीलिताक्ष्णो स्थाप्यतां। करतले चषकस्याकारं निमीलिताक्ष्णोः स्थाप्यताम्। अक्षि सूक्ष्मव्यायामात् अक्षिस्वास्थ्यवर्धनम्। अक्षि सूक्ष्मव्यायामात् अक्षिस्वास्थ्यवर्धनम्।